नमो नमः। शृण्वन्तु कथामेकां भगीरथस्य प्रयत्नः। सूर्यवंशस्य राजा सगरः सः एकदा अश्वमेधयागं कृतवान्। यागस्य अन्ते याग अश्वः तत्र तत्र सञ्चारं कृतवान्। अश्वमेधं कृत्वा सगरः स्वयम् इन्द्रः भविष्यति इति देवेन्द्रस्य असूया आसीत्। तस्मात् सः यागस्य विघ्नं कर्तुं मार्गं चिन्तितवान्। ततः सः अश्वं गृहीत्वा पाताललोके कपिलमुनेः पुरतः स्थापितवान्। तदा मुनिः तपः कुर्वन् ध्याने आसीत्। अतः सः किमपि न ज्ञातवान्। सगरस्य 60,000 पुत्राः अश्वम् अन्वेष्टुं सर्वत्र गतवन्तः। अन्ते ते पातालं गतवन्तः। तत्र मुनेः पुरतः तम् अश्वं दृष्टवन्तः। मुनिः एव चौरः इति चिन्तयित्वा ते तं निन्दितवन्तः। कुपितः मुनिः तान् सगरपुत्रान् अग्निना दग्धवान्। ते भस्मरूपेण तत्र पाताललोके स्थितवन्तः। तेषां सद्गतिः न अभवत्। सगरस्य वंशे भगीरथस्य जननम् अभवत्। सः स्वपूर्वजान् स्वर्गं नेतुं निश्चितवान्। यदा गङ्गायाः जलं भस्मं स्पृशति तदा एव सगरपुत्राणां पापस्य नाशः अपि भविष्यति इति भगीरथस्य निश्चयः। तस्मिन् काले भूलोके गङ्गा न आसीत्। आकाशमार्गे तस्याः प्रवाहं सोढुं भूमिः शक्ता न आसीत्। तां प्रवाहं ग्रहीतुं परमेश्वरः एव शक्तः आसीत्। तस्मात् ईश्वरं ध्यात्वा तपं कृतवान् भगीरथः। सहस्रवर्षानन्तरम् एवम् ईश्वरः आकाशगङ्गां स्वजटासु ग्रहीतुम् अङ्गीकारं दत्तवान्। एवं सा नदी ईश्वरस्य जटासु प्रथमं पतितवती। आकाशगङ्गा तदा गर्विता आसीत्। कथम् एषः ईश्वरः मां धारयितुं शक्तः इति चिन्तितवती सा। तस्याः गर्वं ज्ञात्वा शिवः तां केशेषु एव निक्षिप्तवान्। अतः नद्याः एकः जलबिन्दुः अपि बहिः भूमौ न पतितः। भगीरथः दुःखितः अभवत्। सः पुनः तपः कृतवान्। सहस्रवर्षानन्तरं शिवः तस्य पुरतः प्रत्यक्षः अभवत्। हे ईश, नदीं भूमौ विसृजतु इति भगीरथः प्रार्थितवान्। तां प्रार्थनाम् अङ्गीकृत्य शिवः नद्याः जलं भूमौ विस्पृष्टवान्। भगीरथः नदीं भूमितः पातालं नीतवान्। पाताले प्रवहन्ती गङ्गा सगरपुत्राणां भस्मानि स्पृष्टवती। सगरपुत्राः स्वर्गलोकं गतवन्तः। इत्थं भगीरथस्य प्रयत्नाः अपूर्वाः। सः गङ्गां भूमौ आनीतवान् इति कारणेन एव तस्याः नद्याः भागीरथी इति अन्यत् नाम। उक्तं च विघ्नैः मुहुर्मुहुः प्रतिहन्यमानाः प्रारब्धमुत्तमजनाः न परित्यजन्ति। धन्यवादः।